प्यारे भक्तों, आज हम आपको भगवान गणेश का एक ऐसा सर्वशक्तिशाली चमत्कारिक मंत्र बताने वाले हैं जिसका नियमित 108 बार जाप या श्रवण से आपकी धन संपत्ति में लाभ होगा। वहीं जीवन में आने वाली सभी छोटी बड़ी परेशानियों से छुटकारा मिलेगा। इस मंत्र के श्रवण मात्र से ही जीवन का बड़े से बड़ा दुख भी पलक झपकते ही दूर हो जाता है। यह गणेश जी का एक ऐसा शक्तिशाली मंत्र है जिसके सामने बड़े से बड़ा शत्रु और बड़ी से बड़ी परेशानी भी घुटने टेक देती है। और इस मंत्र को सुनने से आपके घर में चारों तरफ से बरकत शुरू हो जाएगी, धन आने के सभी मार्ग खुल जाएंगे। अगर आप भगवान गणेश पर पूरा विश्वास करके इस मंत्र को सुन भी लेते हैं तो मैं यकीन दिलाता हूँ विघ्नहर्ता भगवान गणेश की कृपा से आपके जीवन में सब अच्छा ही अच्छा होगा। प्यारे भक्तों, अगर आपके जीवन में दुख बहुत ज़्यादा है तो आपको इस मंत्र का नियमित 108 बार श्रवण अवश्य करना चाहिए। तो आइए भगवान गणेश की कृपा पाने के लिए इस मंत्र का श्रवण पूरा 108 बार कर लेते हैं। लेकिन उससे पहले वीडियो को दिल से एक लाइक और हमारे चैनल मंत्र मोक्ष को सब्सक्राइब करना बिल्कुल ना भूलें। प्यारे भक्तों, मंत्र कुछ इस प्रकार है। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड एकदं श्री त्र्यंबकः नीलग्रीवो लंबोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचंद्रो दशमस्तु विनायकः गणपति हस्तिमुखो द्वादशारे यजेन्द्रणम्। ओम गणपूज्यो वक्रतुंड
एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्डे एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो
विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः
गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्
ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रम् ॐ गणपूज्यो वक्रतुण्ड एकदं त्र्यम्बकः
नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो
दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो
द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्रित्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विघ्नराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्। ॐ गणपूज्यो वक्रतुण्ड
एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम् ॐ गणपूज्यो वक्रतुण्ड एकदंष्ट्री त्र्यम्बकः नीलग्रीवो लम्बोदरो विकटो विग्रहराजकः धूम्रवर्णो भालचन्द्रो दशमस्तु विनायकः गणपतिहस्तिमुखो द्वादशारे यजेन्द्रणम्।